व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लाश्रीरमृतविशदैरंशुभिप्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। अद्य यथासंख्यमनुदेशः समानाम् इति सूत्र विषये व्याख्यानं भविष्यति। पूर्वदिने तावत् तस्लोपहित सूत्र विषये विचारः सञ्जातः। यथासंख्यमनुदेशः समानाम् इत्यत्र एतस्य किं तात्पर्यम् इति पूर्वं विचारणीयं वर्तते तत्सूत्रस्य। एतस्य सूत्रस्य वृत्तिः समसंबंधी विधिर्यथासंख्यं स्यात् इति वर्तते। अत्र समसंबंधी विधिर्यथासंख्यं स्यात् इति तु वृत्तेः स्वरूपं वर्तते। अत्र यथासंख्यम् इत्यत्र संख्याम् अनतिक्रम्य यथासंख्यम् संख्या शब्दस्य तत्र यथा इत्यव्ययेन समासे सति यथासंख्यं रूपं निष्पद्यते। अनुदेशः भवति। अनुदेशः समानम् इत्यत्र अनुदेशः इत्यस्य किं तात्पर्यम्? अनुदिश्यते इति अनुदेशः। अनुदिश्यते नाम पश्चात् उच्चार्यते। समानां समसंख्यानां समं परिपठितानाम् उद्देशिनाम् अनुदेशिनां च यथाक्रमम् उद्देशिभिः अनुदेशिनः तत्र सम्बध्यन्ते इति एतस्य स्वरूपम् आयाति। अनुदेशिनः नाम आदेशाः। तत्र अनुदेश इति कथनात् उद्देशिनां स्वतः एव तेषां ग्रहणं भवति। यतोहि यत्र विधेयः तत्र उद्देश्यम् अपि भवितुमर्हति। उद्देश्यं विना विधेयस्य असम्भवात् इति कृत्वा अत्र अनुदेशः इति पदेन उद्देशिनामपि ग्रहणं भवति। अत्र यथासंख्यम् इत्यस्य सिद्धान्तकौमुद्यां लघुसिद्धान्तकौमुद्यां तावत् अत्र समसंबंधी विधिर्यथासंख्यं स्यात् इत्युक्तं वर्तते। समसंबंधी विधि इत्यस्य किं तात्पर्यं भवति इति अत्र विचारणीयमस्ति। अत्र एतस्मिन् विषये उच्यते यत्
उद्देश्य विधेयानां तत्र समसंख्याकानां यत्र उद्देश्यं विधेयश्च तत्र समान संख्याकं भवति। अत्र यथा तत्र एचो यव इत्यत्र एचः चत्वारः सन्ति एको ऐ औ, एवमेव तत्र आदेशाः अपि चत्वारः सन्ति आय अव आय आव। अत्र समसंख्याकत्वं वर्तते। देश्यानि अपि चत्वारि, आदेशाः अपि चत्वारः सन्ति। फलतः अत्र एतस्य सूत्रस्य प्रवृत्तिर्जायते। अत्र अनेके विचाराः भवन्ति। किम् एतत्सूत्रम् उद्देश्य विधेय विषये प्रवर्तते अथवा अन्यत्रापि प्रवर्तते। यथा तत्र एवं विदृश्यते निमित्त विषयेपि एतस्य प्रवृत्तिर्जायते। यथा तत्र एकं सूत्रं वर्तते, गमो ह्रस्वादचि गमो नित्यम्, ह्रस्वात् परो योऽङ्गम् तदन्तं यत् पदं तस्मात् परस्याचो गमुडागमः स्यात्। अत्र ह्रस्वात् परयोगं तदन्तं यत् परं तस्मात् परस्याचः गमुड् स्यात् इति उक्तं वर्तते। अत्र अचः गमुडागमः भवति। अचः तत्र अनेके सन्ति। गमुड् आदेशः त्रयः। तर्हि अत्र कथं स्थान्यादेशभावस्य समसंख्याकत्वम्? अत्र आदेशाः त्रयः सन्ति, उद्देश्यानि अनेकानि सन्ति। अतः अत्र किं करणीयम्? एवम् अन्यत्रापि दृश्यते। फलतः अत्रापि एतस्मिन् विषये कश्चन विचारः करणीयः भवति। अत्र यद्यपि एतादृशः विचारः अत्र नास्ति, अत्र तु केवलम् उद्देश्य विधेय विषये एव चिन्तनं तादृशम्। किन्तु एतस्मिन् विषये किं करणीयम्? एवमेव अन्यत्रापि तादृशः विचारः भाष्यस्य अनन्तरम् एतस्मिन् विषये अयं जनः विचारं करिष्यति। अधुना भाष्यविषये किं विचारितं वर्तते तस्मिन् विषये किञ्चित् विचारः प्रवर्तते एतस्य जनस्य। भाष्ये तावत् विचारः भवति, पूर्वं प्रदीपकारः एतस्य सूत्रविषये एव किञ्चित् स्वकीयं विचारं प्रस्तौति। संख्यानं गणनम् उच्यते। यथा संख्यम् इत्यत्र संख्यानम् इति गणनम् इत्यर्थः। अनुदेशशब्दस्य सम्बन्धिशब्दत्वात् उद्देशस्य आक्षेपः, यथा पूर्वस्माभिः उक्तमस्ति। अतः एतस्य अर्थः भवति सूत्रस्य समानां समसंख्याकानां मध्ये यथा गणनम् उद्देशिभिः सह अनुदेशिनः सम्बध्यन्ते इति एतस्य सूत्रस्य अर्थः। इत्येवं कैयटेन एवं भूतः अर्थः एतस्य उपस्थापितः।
यत् संख्या इति वर्तते, यत् संख्याम अनतिक्रम्य क्रम गणनाम अतिक्रम्य अनतिक्रम्य इति यथा संख्यम अनुदेशानाम आदेशः अनुदेशः अर्थात आदेश शब्द सत्वात् तत्संबंधिनः उद्देश्यानां तत्र आक्षेपः भवति उद्देश्य शब्दस्य। अतः अत्र समसंख्यानां मध्ये यथा गणनम् उद्देश्यैः सह अनुदेशिनः सम्पद्यन्ते। अर्थात यथा तत्र या गणना उद्देश्यानां वर्तते, या च गणना विधेयानां वर्तते, आदेशानां वर्तते, तर्हि तत्र क्रमेण ते आदेशाः उद्देश्यानां स्थाने भवन्ति। प्रथमस्य प्रथमः, द्वितीयस्य द्वितीयः, तृतीयस्य तृतीयः, चतुर्थस्य चतुर्थः, एवं रूपेण अत्र विचारः सञ्जातः। नागेशभट्टः अपि एतस्मिन् विषये किञ्चित् स्वकीयं मतं प्रस्तौति। संख्या शब्दस्य एकत्वादिरूढस्य ग्रहणे वाक्यार्थानुपत्तिः अतः यौगिक आचष्टे। अत्र संख्या शब्दस्य यदा एकत्व इत्युक्ते बहुत एव रूपेण तत्र गणना क्रियते, तर्हि अत्रत्यं यद्वाक्यं तस्य वाक्यार्थस्य यत् अनुचिन्तनं तन्न भवितुमर्हति सम्यक्तया। अतः अत्र संख्याशब्दः गणनापरः, गणसंख्याने संख्यानं सम्यक्ख्यानं प्रकथनम् इत्यर्थः। सम्पूर्वख्या प्रकथने धातोः लुट् प्रत्यये कृते संख्यानम् इति रूपं निष्पद्यते। संख्यानं गणनम् इत्यर्थः। सम्यक्ख्यानं कथनं गणनम् इत्यर्थः। तस्मिन्नेव अर्थे अत्र वर्तते। गणनं नाम तत्क्रमः। एवं नागेशभट्टः व्याख्यानं। सूत्रे अनुदेशः पश्चात् उच्चार्यमाण संबंधः। देशं पश्चात् इति अनुदेशः। अत्र उद्देश्यनुदेशिन उच्चार्यमाणाः उच्चार्यमाण प्रतिपाद्याश्च। उद्देश्यनुदेशिनः उच्चार्यमाणाः उच्चार्यमाणानाम् उच्चार्यमाण प्रतिपाद्याश्च। उच्चार्यमाणाः अपि भवन्ति, उच्चार्यमाण प्रतिपाद्याः अपि भवन्ति। उद्देश्यानुदेश शब्दौ पूर्वोच्चार्यमाणाः पश्चात् उच्चार्यमाणपरम्। अत्र उद्देश्य अनुदेश शब्दौ पूर्वोच्चार्यमाण पश्चात् उच्चार्यमाणपरम्। अर्थात उद्देश्यानां पूर्वम् उच्चारणं भवति, आदेशानां पश्चात् उच्चारणं भवति। अतएव उद्देश्यानुदेश शब्दौ पूर्वोच्चार्यमाण पश्चात् अनुच्चार्यमाण परौ न तु उद्देश्य विधेय इति अत्र विचारः। पूर्वोच्चार्यमाण पश्चात् उच्चार्यमाण यथा इत्थम अर्थः क्रियते तदन कुत्रापि दोषः। चेत् उद्देश्य विधेय विषयेव चिन्तनं क्रियते तदा दोषः भवति। अत्र उद्देश्य शब्दः पूर्वोच्चार्यमाणपरः, अनुदेश शब्दः पश्चात् उच्चार्यमाणपरः। तत्र पूर्वोच्चारणं कदाचित् उद्देश्यानां भवति, कदाचित् निमित्तानां भवति, कदाचित् तत्र अर्थदृष्ट्यापि विचारः भवति। यत्र कुत्रापि पूर्वोच्चार्याणां समसंख्यानं वर्तते तत्र आदेशानां तद्रीत्यैव क्रमशः विधानं भवति इति तात्पर्यं वर्तते।
अन्यथा किं स्यात् असूर्य ललाटयोः इत्यत्र दोषः प्रसज्येत। अत्र असूर्यं पश्या राजदारः ललाटं तपः सूर्यः। एवं अत्र विचारः तत्र कृतः वर्तते। फलतः तत्र दोषः स्यात्। अतः अत्र उद्देश्य विधेय परौ एतौ उद्देश्य अनुदेश शब्दौ नास्तः अपितु पूर्वोच्चारण परः उद्देश्य शब्दः पश्चादुच्चारण परः तत्र अनुदेश शब्दः। अतः अत्र दोषः न भवति। भाष्यकारः अत्र विचारयति किम् उदाहरणम्, एतस्य सूत्रस्य किम् उदाहरणम् अत्र वर्तते। उत्तरं भवति इको यणचि दध्यत्र मध्वत्र। अर्थात यथासंख्यम् अनुदेशः समानः इति सूत्रस्य इको यणचित् सूत्रम् उदाहरणं भवति। तस्य प्रयोगाः वर्तन्ते यथा दध्यत्र मध्वत्र। कथम् इको यणचित् सूत्रं भवति एतस्य उदाहरणम्? कैयटः अत्र प्रतिपादयति इक् शब्देन चत्वारः स्थानिनः प्रत्यायन्ते यण शब्देन चत्वारः आदेशाः इत्यर्थतः अस्ति संख्यासाम्यम्। पश्चात् यद्यपि कारादिभिः बहूनां ग्रहणात् वैषम्यं तथापि प्रथमतः अस्त्येव संख्यासाम्यम्। इत्यस्य किं तात्पर्यम्? अत्र एवं वर्तते यत् इक् शब्देन चत्वारः इ उ ऋलृ एते वर्णाः अत्र प्रतीयन्ते। यण शब्देन चत्वारः एव या व र ल एवं रूपेण वर्तन्ते। अत्र आदेशः अत्र चत्वारः स्थानिनः चत्वारः, अतः अत्र संख्यासाम्यं वर्तते। फलतः अत्र क्रमशः कार्यं भवति। प्रथमस्य प्रथमः, द्वितीयस्य द्वितीयः, तृतीयस्य तृतीयः, चतुर्थस्य चतुर्थः। एवं रूपेण अत्र उदाहरणं भवति। यथा दधि अत्र मधु अत्र। दधि घटकः इकारः, मधु घटकः उकारः। इकारः प्रथमः, तस्य स्थाने आदेशः प्रथमः यकारः भवति। उकारः द्वितीयः, द्वितीयस्य उकारस्य स्थाने द्वितीयः यण् वा भवति। एवं रूपेण दध्यत्र मध्यत्र इति प्रयोगयोः सिद्धिः जायते। किन्तु अग्रे कैयटः वदति पश्चात् यद्यपि इकारादिभिः बहूनां ग्रहणात् वैषम्यं तथापि प्रथमतः अस्त्येव संख्यास्यामः। कारणम् इत्थमस्ति यत् इकारः तत्र 18 विधा, उकारः 18 विधा, लृकारयोः संख्या 30 वर्तते। आहत्य 66 येषां गणना भवति। उद्देश्यानि 66 वर्तन्ते। आदेशः 4 एव। यद्यपि केषाञ्चिन् मते तत्र गुणाः अभेदकाः इति पक्षं स्वीकृत्य यवला द्विधाः इति मत्वा आदेशानामपि संख्या 7 भवति इति वक्तुं शक्यते। तथापि केचन इत्थमपि स्वीकुर्वन्ति यत् तत्र गुणः अभेदकः इति पक्षमादायेपि विधेये तत्र ते वर्णाः स्व तत्र
भेदस्य बोधकाः न भवन्ति। अर्थात् तत्र यकाराः वकाराः लकाराः यथा उच्चरिताः वर्तन्ते तत्तस्यैव बोधकाः भवन्ति, स्वभेदस्य बोधकाः न भवन्ति इति वक्तुं शक्यते। अप्रत्यय इति इत्यनेन निषेधात् अणुसवर्णस्य अप्रत्यय इति सूत्रे इत्थमपि केषाञ्चिन् मतं। फलतः अत्र अयं दोषः प्रवर्तत एव, अर्थात् अत्र यथासङ्ख्यमनुदेशमानाम् इति सूत्रेण पश्चात् विचारसमये एतस्य प्रवृत्तिः न भवितुमर्हति, किन्तु पूर्वप्रवृत्तौ प्रथमतः अस्त्येव संख्यास्यमिति वदति। एतस्मिन् विषये नागेशभट्टः पश्चात् पीति इति प्रतीकमादाय कैयटस्य वदति। इक्पदोपस्थिते कारादिभिः गृहीत दीर्घादि घटित वाक्यार्थबोधे इत्यर्थः। वस्तुतः तेषाम् अनुचरितत्वेन न ग्राह्यकत्वं, किन्तु इक् शब्देन इक्त्वेन यण्त्वेन च अयुण् इत्यादौ तत्तद्व्यक्ति विशेषणतया गृहीत जाति चतुष्टयोपस्थितिरिति यथासंख्य निर्वाह पश्चात् प्रथमतः इत्यादि चिन्तमेव न च जाति पक्षे सावरणेन ऋकारयोः परत्वात् जात्यति देश एव इति वाच्य ऋकारस्य लकारापत्तिः ऋदित् इति भेदे निर्देशेन तदति देशा नित्यत्वेन दानाभिधानात् वा इति बोध्यम्। अत्र तात्पर्यं वर्तते यत् पदोपस्थित इकारादिभिः दीर्घादीनां यदा ग्रहणं भवति तया रीत्या अत्र जायते। एते कथयन्ति वस्तुतः तेषाम् अनुच्चरितत्वेन उच्चारितः एव शब्दः प्रत्यायको भवतु नाम उच्चरितः। अत्र उच्चारणं ह्रस्वस्य एव वर्तते, ह्रस्वस्य इकारस्य उकारस्य ऋकारस्य लृकारस्य। यद्यपि अणुदिश्सवर्णस्य प्रत्यय इत्यनेन दीर्घादीनामपि विग्रहणं भवितुम् अर्हति, उद्देश्यघटकतया तत्र शक्तिः वर्तते। अर्थात् इकारः तत्र अष्टादशानां संज्ञकः, उकारः अष्टादशानां संज्ञकः, ऋकारः 30 संज्ञा, लृकारः 30 संज्ञा, एवं रूपेण स्वरूपं वर्तते। तेन आहत्य 66 भेदाः इकः प्रवर्तन्ते इति वक्तुं शक्यते। अतएव अत्र कथयति यत् व्यक्तिविशेषणतया तथा वक्तुं शक्यते। गृहीत जाति चतुष्टयोपस्थित यथासंख्य निर्वाह, अर्थात अत्र इकारः इत्त्वजात्यवच्छिन्नः, उकारः उत्त्वजात्यवच्छिन्नः, ऋकारः ऋत्वजात्यवच्छिन्नः, लृकारः लृत्वजात्यवच्छिन्नः। आहत्य तत्तज्जात्यवच्छिन्नत्वेन एते चत्वारः एव भवन्ति इति कृत्वा यत्र यथासङ्ख्यसूत्रेण निर्वाहः भवितुमर्हति इति पक्षः। अत्रोच्यते जातिपक्षेऽपि सावरणेन ऋकारयोः परस्य जात्यति देशः अत्र स्यात्, परस्पर जात्य देशः स्यात्। अर्थात् ऋकारे ऋत्वजातिः लृकारे लृत्वजातिः इति तु सामान्यं, किन्तु सावरण्यात् ऋकारेऽपि लृत्वजातिः भवेत्, लृकारेऽपि ऋत्वजातिः भवेत्। तदा अत्र किं समाधानं विधेयं? तेन किं स्यात्? कदाचित् ऋकारस्य स्थाने लकारस्य इति तत्र दोषः। सावरणे यदा ऋकारेऽपि लृत्वजातिः लृकारेऽपि ऋत्वजातिः तदा कदाचित् ऋकारस्थाने लकारः स्यात्, लृकारस्थाने रेफा स्यात् इति दोषः। एतस्मिन् विषये
समादधाति नागेशभट्टः यत् पाणिसूत्रेषु रिदित लृदित इति कथनं वर्तते। रिदित लृदित इति भेदेन निर्देशात् एतद् ज्ञाप्यते यत् ऋत्वजात्यवच्छिन्नः तस्य स्थाने रेफा, लृत्वजात्यवच्छिन्ने छिन्नायः तस्य स्थाने लकारः भवति। एवं रूपेण यदा व्याख्यायते तदा दोषः न भवति। इत्थं विचारः तत्र समायाति। इत्थं इको यणचि इति सूत्रं तस्य प्रयोगाः यथा संख्यमनुदेशाः समानाम् एतस्य उदाहरणत्वेन एतेषां स्वरूपम् आयाति। भाष्यकारः कथयति नैतदस्ति स्थानेन्तरतमेनापि एतत्सिद्धम्। अर्थात् स्थानेन्तरतमः इति सूत्रेणापि एतेषां तत्र समाधानं भवितुमर्हति। एतत् सूत्रं तस्य प्रयोगाश्च यथा संख्यमनुदेशाः समानाम् एतस्य उदाहरणं न भवितुमर्हति। एवं रूपेण एतस्य खण्डनं कृतं भगवता भाष्यकारेण। अन्यत् उदाहरणं दीयते इदं तर्हि तस्थस्थमिपां तां तं तामः इति उदाहरणं भवति। यतोहि अत्र तस्थस्थमिप् एते उद्देश्यविशेषाः चत्वारः, विधेय विशेषाः अपि चत्वारः, तां तं त अम्। अतः प्रथमस्य प्रथमा, द्वितीयस्य द्वितीया, तृतीयस्य तृतीया, चतुर्थस्य चतुर्था भवितुमर्हति। अतः एतत् सूत्रम् एतस्य उदाहरणं भवितुमर्हति। इत्थं प्रतिपादितम्। अत्र विचारः भवति एतस्मिन् विषये भाष्यकारः पुनः शङ्कते ननु चैतदपि स्थानान्तरतमे नैव सिद्धम् कुत आन्तर्यम् एकार्थस्य एकार्थः द्व्यर्थस्य द्व्यर्थः बहुवर्थस्य बहुवर्थः भविष्यति। अत्रापि उच्यते स्थानेन्तरतमः इति सूत्रेण एतस्यापि सिद्धि भवितुमर्हति। कथं भवितुमर्हति? यतोहि तत्र आन्तर्यं गृह्यते। अत्र किम् आन्तर्यं स्यात्? अत्रोच्यते अत्रापि अर्थकृत आन्तर्यं वर्तते। कीदृशः? एकार्थस्य एकार्थः भविष्यति, द्व्यर्थस्य द्व्यर्थः, बहुवर्थस्य बहुवर्थः भविष्यति। यथा तस् थस् तस् प्रत्ययः द्व्यर्थकः, थस् प्रत्ययः द्व्यर्थकः, थ प्रत्ययः बहुवर्थकः, मिप् प्रत्ययः एकार्थकः। तर्हि द्व्यर्थस्य द्व्यर्थस्य द्व्यर्थः, एकस्य एकार्थस्य एकार्थः, द्व्यर्थस्य द्व्यर्थः, बहुवर्थस्य बहुवर्थः। अर्थकृत आन्तर्येण अत्र स्थानेन्तरतमः इति सूत्रेण भवितुमर्हति। यथा संगमनुदेशः समानाविति सूत्रस्य एतदपि उदाहरणं न भवितुमर्हति इति द्वितीयः अपि उदाहरणविशेषः यः दत्तः वर्तते तस्यापि निराकरणं भगवता भाष्यकारेण अत्र विहितम्। अन्यत् तत्र दीयते उदाहरणं तुदी शलातुर्वर्मति कूचवराढ्ढक् क्षणढञ्यकः इति सूत्रं भवति। अत्र कथम् एतस्य उदाहरणत्वं वर्तते तावत् प्रतिपाद्यते।
उच्यते तावत्। अत्र एवमस्ति तूदी शलातुर वर्मति कूचवार एते शब्दाः सन्ति। एतेभ्यः क्रमशः ढक् क्षण ढय अक् एते प्रत्ययाः भवन्ति। अत्र क्रमशः अत्र तु शूल तुदी शब्दः शलातुर शब्दः वर्मति शब्दः कूचवार शब्दः एते चत्वारः शब्दाः उद्देश्यत्वेन गृहीताः। प्रत्ययः अपि चत्वारः सन्ति। ढक् क्षण ढय अक् ढय यक्। अत्र एतेषु चतुर्षु उद्देश्य विधेय भूतेषु सत्सु अत्र यथासंख्यमनुदेशः समानिति सूत्रेण अत्र विचारः भवति। यतो हि उद्देश्यानपि चत्वारि अत्र विधेयाः अपि चत्वारः सन्ति कृत्वा अत्र एतद् उदाहरणं भवितुमर्हति। फलतः तुदी शब्दात् अत्र ढक् प्रत्ययः, शलातुर शब्दात् क्षण प्रत्ययः, वर्मति शब्दात् ढय प्रत्ययः एवं कूचवार शब्दात् यक् प्रत्ययः। तेन तौदेयः शालातुरीयः वार्मतेयः कौचवार्यः एते प्रयोगाः तत्र सिद्ध्यन्ते। इत्थम् एतद् उदाहरणं भवितुमर्हति। अत्र प्रश्नः भवति किमर्थम् इदमुच्यते। अनेन आयातं यतो हि समाधाने सति तत्र कश्चन आक्षेपः भाष्यकारेण विहितः। फलतः भाष्यकारः मन्यते यत् यथासंख्यमनुदेशः समानाम् इत्यस्य मुख्यम् उदाहरणं यद् भवितुमर्हति यत्र कस्यचिदपि अन्यस्य परिभाषा सूत्रस्य प्रवृत्तिं न भवितुमर्हति तत् उदाहरणं वर्तते तुदी शलातुर वर्मति कूचवाराट् ढक् क्षण ढय यकः। तात्पर्यम् एतस्य उदाहरण विषये यः विचारः सः सम्पन्नः। अधुना सूत्र प्रयोजन विषये विचारः प्रवर्तते। किमर्थमिदमुच्यते इति प्रश्नः। भाष्यकारः तत्र वार्तिककारः वार्तिकं पठति। संज्ञा समास निर्देशा सर्वप्रसंगोनुदेशस्य तत्र यथासंख्यवचनं नियमार्थम्। किं तात्पर्यम् एतस्य? तत्र निर्देशाः ये भवन्ति ते संज्ञया भवन्ति समासैश्च भवन्ति। संज्ञया समासैः निर्देशाः क्रियन्ते। संज्ञा विषये कथम्? यथा संज्ञा तावत् परस्मैपदानाम् अडल थुथुस्थळ थुषळल्वमाः। अत्र परस्मैपद शब्देन उद्देश्यानि कथितानि सन्ति। फलतः अत्र साक्षात् उद्देश्यानां पृथक्तया उच्चारणं नास्ति, विधेयानां पृथक्तया उच्चारणमस्ति। तत्र सामान्यतया अन्येन उपायेन यथासंख्यं विधानं न भवितुमर्हति इति कृत्वा अत्र एतत् सूत्रं पठ्यते यथासंख्यमनुदेशः समानम्। यतो हि अत्र संज्ञापदेन ज्ञाप्यानि यानि उद्देश्यानि तेषां स्थाने क्रमशः अडलादयः भवन्ति इति येन रूपेण ज्ञायते। एवमेव समास विषये समासैः कुत्र तदेव सूत्रं तुदी शलातुर वर्मति कूचवराट् ढक् क्षण ढय यकः। अत्र तुदी शब्दः शलातुर शब्दः वर्मति शब्दः कूचवर शब्दः। तुदी च शलातुरश्च वर्मति च कूचवारश्च येषां समाहारः
तुदीशलातुर्वर्वती कूचवारम तस्मात् तुदीशलातुर्वर्वती कूचवरात्। अत्र अनेन समस्तेन शब्देन समूहः ज्ञाप्यते। एवमेव प्रत्यय विषयेपि ढक् च क्षण च ढय च यक् इति ढक् क्षण ढय यकः। अत्र इतरेतर द्वन्द्वः तत्र च समाहार द्वन्द्वः अतएव एकवचनम् इति वक्तुं शक्यते। फलतः अत्र समासेन समस्तेन पदेन तत्र ज्ञातानि यानि उद्देश्यानि तेषां पृथक्तया ग्रहणं न भवितुमर्हति। अतएव एतत् सूत्रं पठ्यते। फलतः समासेन ये उद्देश्यानि यानि उद्देश्यानि ज्ञापितानि भवन्ति तेषां स्थाने क्रमशः एते ढगादयः प्रत्ययः भवन्तु। एतदर्थम् एतत् सूत्रम् आवश्यकम्। भाष्यकारः प्रतिपादयति तथैव संज्ञा समास निर्देशात् एतस्मात् कारणात् सर्वप्रसंगः सर्वेषां स्थाने सर्वेषां प्रसंगः स्यात्। सर्वस्य उद्देश्य सर्वानुदेशः प्राप्नोति। इष्यते च यत् समसंख्यं यथा स्यात्। अर्थात् प्रथमस्य प्रथमा द्वितीयस्य द्वितीय एवं रूपेण क्रमेण तत्र तस्य तस्य उद्देश्य स्थाने तत्तत् आदेशः स्यात् इति। आदेशः स्यात् प्रत्ययो वा स्यात् विधेयः स्यात् इति सामान्येन कथनं। विधेयपदेन तत्र आदेशस्यापि ग्रहणं प्रत्ययस्यापि ग्रहणम् आगमस्यापि ग्रहणं भवति। अतः अत्र यथासंख्यं स्यात्। तर्हि तत् कथं सिद्धेत्? केनापि यत्नेन। तच्च अंतरेण यत्नं न सिद्ध्यति। यदा किमपि यत्नं कश्चन यत्नः न स्यात् तर्हि तस्य सिद्धिर्न भवितुमर्हति। फलतः अत्र एतत् यत् सूत्रं वर्तते यथासंख्यवचनं नियमार्थं। नियमार्थं नाम अत्र नियमं विदधाति। अरे नियमार्थं नाम नियमसूत्रं भवति वा? एवं नास्ति। नियमार्थं नाम तत्र परिभाषासूत्रम्। अनियमे नियमकारिणी परिभाषितरीत्या यथासंगमनुदेशानाम् इति सूत्रं परिभाषाशास्त्रं भवति। तत्र परिभाषाशास्त्रम् एतत् तत्र नियमनं विदधाति। प्रथमस्य स्थाने प्रथमः, द्वितीयस्य द्वितीयः, तृतीयस्य तृतीयः, चतुर्थस्य चतुर्थः एवं रूपेण तत्र अनेन तथा व्यवहारः क्रियते। एतन् विश्वे कैयटः अपि किञ्चित् व्याख्याति। परस्मैपदानां णनुत् इति संज्ञया सर्वे युगपद प्रत्यायन्ते इति नास्ति पाठक्रमाद्व्यवस्था। एतदर्थं लोकेऽपि अजाभिधनौ देवदत्तयज्ञदत्तौ इति तापि समासः। भाष्येऽपि अयं प्रयोगः समागतः। तत्र अजाभिधनौ देवदत्तयज्ञदत्तौ न जाने कस्य अजाधनं कस्य वयः। अतएव अत्र विचारः क्रियते। रूपेण भाष्ये तादृशः विचारः। तमेव विचारम् अत्र कैयटः प्रस्तुतवान्। समास निर्देशे नास्ति क्रम नियमः। समाद्धेतो एतत् शास्त्रम् उच्यते। तो शास्त्र वचन सामर्थ्यात् अत्र संज्ञया भाविताः ये तत्र तिवादयः तेषां स्थाने डलादयः भवन्ति। एवं समस्तेन शब्देन भावितानि यानि उद्देश्यानि तेषां स्थाने क्रमशः तानि ते विधेयाः भवन्ति इति वक्तुं शक्यते। द्वन्द्वे अनेकावयवात्मकः समुदायः एकेनैव शब्देन प्रत्यायते। द्वन्द्वे अत्र द्वन्द्वे नाम अत्र समाहारद्वन्द्वे विषये। यतो हि इतरेतरद्वन्द्वे तु समुदायसने तत् प्रत्येकम् उपस्थितिर्भवति, किन्तु समाहारद्वन्द्वे तु समुदायस्य उपस्थितिर्भवति। अतएव यतो हि अत्र तुदी शलातुर इत्यादि वाक्ये
तत्र समाहारद्वन्द्वः एव। तो द्वन्द्वे अनेकावयवात्मकः समुदायः, अतएव समुदाय इति शब्दस्य प्रयोगः अत्र वर्तते। समुदायः एकेनैव शब्देन प्रत्याय्यते, अर्थात् तेन समस्तेन शब्देन तेषां प्रत्यायनं भवति। अतः क्रमनियमः न भवितुमर्हति। एतदर्थम् एतत् सूत्रं वदति। प्रश्नः भवति किं पुनः कारणं संज्ञया च समासैश्च निर्देशः क्रियन्ते। संज्ञया यह निर्देशः अत्र परस्मैपदानाम् अणार्थः इत्यादि सूत्रे विहितः। समासेन निर्देशः तुदीशलातुर् इत्यादि सूत्रे सूक्तं वर्तते। किमर्थमेव भूतः निर्देशः क्रियते संज्ञा समासैश्च। उच्यते संज्ञा समास निर्देशः पृथक विभक्ति संज्ञानुच्चारणार्थः। यदा समासे निर्देशः क्रियते, संज्ञा निर्देशः क्रियते, तो तत्तत् शब्दात् तत्र विभक्ति निर्देशः तत्र न क्रियते। तेनैव तस्तेषां सर्वेषां ज्ञानं भवति, उच्चारणे लाघवं भवति। अर्थविधाने तु लाघवं नास्ति। अर्थनिर्धारणं तु पृथक् पृथक्तया एव क्रियते सर्वेषां, किन्तु उच्चारणे लाघवम्। अतएव कथयति संज्ञा समास निर्देश पृथक् विभक्ति संज्ञानुच्चारण, संज्ञानुच्चारणार्थः। संज्ञायाः समासे निर्देशः क्रियन्ते पृथक् विभक्तिः संज्ञिनश्च। पृथक् विभक्तिः अर्थात् पृथक् विभक्तिश्च संज्ञिनश्च मोच्चीचरम्। मोच्चीचरम् इति मा उच्चीचरम्। उच्चीचरम् अत्र चर संशये इति धातु। चुरादिगणस्य तस्य लुङ्लकारे उत्तम पुरुषैकवचने अचीचरम् इति भवति। अत्र माङ् इति उत्पदम्, उत इति उपसर्गः, तेन मोच्चीचरम् अर्थात तत्र यह उच्चारण करता है अहम अन्यः वा कश्चन वा सः तत्र तस्मिन् विषये संशयं न प्राप्नोति इत्यर्थः। एतदर्थम् एतत् कथनं वर्तते। तेन उक्तं पृथक् विभक्ति संज्ञिनश्च मोच्चीचरम् इति धिया तादृशः निर्देशः अहं संज्ञया समासैश्च निर्देशः यथा मैं अस्माभिः क्रियन्ते, अर्थात् अस्माभिः नाम या मया तत्र पाणिनिना ये निर्देशः तादृशः क्रियन्ते, तेन पृथक् विभक्ति संज्ञिनश्च मोच्चीचरम् सन्देहः न भवति। एवं रूपेण तत्र अथवा तत्र तेषां पृथक् विभक्तिकरणं न भवति, पृथक् संज्ञाकरणं न भवति, उच्चारणं न भवति। प्रकरणे च सर्वसंप्रत्ययार्थः। प्रकरणे च सर्वेषां संप्रत्ययः भवति। प्रकरणे च सर्वेषां संप्रत्यय यथा स्यात् विदो लटो वा। विदो लटो वा इत्यत्र पृथक् निर्देशः क्रियते। प्रकरणे सर्वेषां संप्रत्यय यथा स्यात् पृथक् निर्देशे क्रियमाणे मसः म इत्येव आनन्तर्यात् सम्बध्येत। व्यवहितानामपि सरितत्वात् अनुवृत्तौ आश्रियमाणायां प्रतिपत्ति गौरव प्रसंगः स्यात्। एतदर्थं सर्वेषां प्रत्ययः यथा स्यात्, एतदर्थं तत्र प्रकरणे च सर्वसंप्रत्ययार्थः तादृशः प्रयोगः भवति। अग्रे तत्र विचारः प्रवर्तते। यतोहि अयमपि यः प्रश्नः आसीत् तस्य समाधानम् अत्र जातम्। अर्थात् सूत्रस्य यत् प्रयोजनम् आसीत् तत् प्रयोजनम् अत्र स्वीकृतम्। अधुना अत्र भिन्नः विचारः आगच्छति। संख्यातानुदेश विषय निर्णयः कथं स्यात् एतदर्थम् अत्र विचारः प्रवर्तते। किं पुनः शब्दतः साम्ये संख्यातानुदेशः भवति आहुषित अर्थतः।
संख्यातानुदेश यह गृह्यते शब्दतः गृह्यते अर्थतो वा गृह्यते। कैयटः एतस्य विषये सम्यक् स्वकीयं व्याख्यानं प्रस्तौति। यद्यपि अर्थे शब्दस्य गुणभावात् अर्थतः एव साम्यं न्याय्यम्। यतो हि शब्दः किमर्थं प्रयुज्यते? अर्थबोधनाय। अर्थे शब्दस्य गुणभावात् प्रयोगसत्वात् अर्थतः एव साम्यं न्यायम्, अर्थतः एव साम्यं ग्रहीतव्यं वर्तते। तथापि शब्दधर्मेणापि अर्थस्य व्यपदेशः दृश्यते, अर्थात् शब्देनामपि अर्थस्य व्यपदेशः दृश्यते। कथं? यथा भ्रमर शब्दः, भ्रमर शब्दस्य परिज्ञानाय दुरेफ शब्दः उच्यते। द्वौ रूपौ यस्मिन् इति दुरेफः। द्वौ रेफौ अर्थेन भवतः, अपि तु शब्दे एव द्वौ रेफौ भवतः भ्रमर इति शब्दे। तो भ्रमर शब्दस्य दुरेफत्वात् विरोफो भ्रमरः इति ज्ञानं भवति, अर्थात् शब्देन शब्दस्यापि ज्ञानं भवति, शब्देन केवलं अर्थस्य ज्ञानं न भवति। एवमेव तत्र विचारः प्रवृत्तः। तथा द्व्यक्षरं मांसं द्व्यक्षरम् अस्ति, द्व्यक्षरम् अस्ति शब्दोऽपि वर्तते, द्व्यक्षरं मांस शब्दोऽपि वर्तते। अत्रापि संदेहः स्यात्। तस्मात् शब्दतः अपि साम्यम् अत्राशङ्कितम्, अर्थात् अर्थतः यथा साम्यं भवति शब्दतः अपि साम्यं भवितुमर्हति इति कृत्वा अत्र प्रश्नः उत्थितः। शब्दतः साम्ये संख्यातानुदेशः भवति आवश्यक अर्थतः इत्ययम् अत्र पक्षद्वयम् अत्र उपस्थापितम्। एतस्य विषये प्रश्नस्य उपरि प्रश्नः भवति, कश्चात्र विशेषः भवतु नाम शब्दतः साम्यं वा स्यात्, अर्थतः साम्यं वा स्यात्, किमत्र विशेषः भवितुमर्हति? अर्थात् कस्मिन् पक्षे दोषः गुणो वा भवति? तत्रोच्यते संख्या साम्यं संख्यतश्चेडलादयः परस्मैपदानां डरौ रसः प्रथमस्यायवयाव एच इति अनिर्देशः। संख्या साम्यं शब्दतश्चेत्, तथा शब्दतः संख्या साम्यं तत्र भवेत् तर्हि ळलादयः परस्मैपदानां भवन्ति, डारौ रसः प्रथमस्य भवन्ति, अयावयाव एचः भवन्ति इति निर्देशः न भवितुमर्हति। यतो हि शब्दतः तेषां तथा साम्यं नास्ति। प्रश्नैपदेन केवलं प्रश्नैपदशब्दः गृहीतः वर्तते, तत्र शब्दतः तु केवलं प्रश्नैपदशब्दः वर्तते। एवमेव अत्र प्रथमस्य इति प्रथमशब्दः एव वर्तते, अत्र एच शब्दः वर्तते, किन्तु विधेयत्वेन अडलादयः डारौ रसः अयाव यवावयाव एते तत्र निर्दिष्टाः सन्ति, तेषां तत्र दोषाः भवन्ति। व्याख्याति जो भाष्यकारः एतद्वार्तिकं संख्या साम्यं शब्दतः चेत् अडलादयः परस्मैपदानां डारौ रसः प्रथमस्य अयवायाव एचः इति अनिर्देशः। अनिर्देशः इत्यस्य किं तात्पर्यम्? अगमकः निर्देशः, अर्थात् अनिर्देश तथा ज्ञानो न भवितुमर्हति। अगमकः निर्देशः इति अनिर्देशः भवति। परस्मैपदानां ढल तु सुस्थलत्वषडल्वमाः इति ढलादयो बहवः परस्मैपदानाम् इत्येकः शब्दः वैषम्यात् संख्यातानुदेशः न प्राप्नोति। एवमेव डारौ रसः प्रथमस्य, डारौ रसः बहवः प्रथमस्य इत्येकः शब्दः वैषम्यात् संख्यातानुदेशः न प्राप्नोति। एचो यवायावः अत्र
अयवा यावो बहवः एचः इत्येकः वैषम्यात् संख्यातानुदेशः न प्राप्नोति एवं रूपेण अत्र दोषः वर्तते। अस्तु तर्हि अर्थतः साम्यं स्वीक्रियते तर्हि अर्थतश्चेत् लिटोर् नन्द्यरीहण सिन्धुतक्षशिलादिषु दोषः। अर्थतश्चेत् लिटोर् नन्द्यरीहण सिन्धुतक्षशिलादिषु दोषो भवति। यथा स्यतासि लिरिटो, अत्र स्यतासि लिरिटो इत्यत्र स्यतास् इति द्वौ प्रत्ययौ विधेयत्वेन वर्तेते। एवं लिरिटो अत्र लित्वेन लिङ् लिटोर् ग्रहणं, तर्हि लिङ् लुट् इति एते त्रयः अत्र उद्देश्यत्वेन स्वीकृताः सन्ति। अतः भाष्यकारः अत्र व्याख्याति स्यतासि लिरिटो स्यतासि लिरिटोः स्यतासि द्वौ लिरिटोरित्यस्य त्रयः अर्थाः। वैषम्यात् अत्रापि संख्यानुदेशः न प्राप्नोति। एवं नन्दिग्रही पचादिभ्यो लोडिन्या च अत्रापि तथैव वर्तते। नन्द्यादयः बहवः सन्ति। एवमेव नन्दादिगणपठिताः शब्दाः अनेके, ग्रह्यादिगणपठिताः शब्दाः अनेके, पचादिगणपठिताः शब्दाः अनेके। प्रत्ययस्तु त्रयः एव सन्ति, ल्यु णिन् अच। अतः अत्रापि दोषः। नन्द्यादयः बहवः, ल्युणिन्यचस्त्रयः। वैषम्यात् तत्रापि संख्यानुदेशः न स्यात्। एवं अरिहणादयः बहवः, गुञ् क्षण कठजिल इत्यादयः 17। वैषम्यात् तत्रापि संख्यानुदेशः न प्राप्नोति। एव सिन्धुतक्षशिलादिभ्यो अणयौ, अत्र सिन्धुतक्षशिलादयः तक्षशिलादयः बहवः सन्ति। अण अय इति द्वौ प्रत्ययौ वर्तेते। अत्रापि संख्या वैषम्या संख्यानुदेशः न प्राप्नोति। तस्माद् हेतोः अर्थे तत्र वैषम्यं वर्तते। एतस्मिन् विषये अन्येपि दोषाः वर्तन्ते, येषां विषये वयं श्वः चर्चां कर्ता स्मः। अद्य अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।